ॐ नमो भगवते वासुदेवाय। सूत उवाच। इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्रागाद्यत्र देवव्रतोपतत्। तदा ते भ्रातरः सर्वे सदश्वैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा। भगवानपि विप्रर्षे रथेन स धनञ्जयः सतैर्व्यरोचत नृपः कुबेर इव गुह्यकैः। दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगाः सह चक्रिणा। तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमा राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम्। पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः स शिष्यो रेणुकासुतः। वसिष्ठजिन्द्रप्रमदस्त्रितो गृत्समदोसितः कक्षीवान् गौतमोत्रिश्च कौशिकोऽथ सुदर्शनः। अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः। शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादयः। तान् समेतान् महाभागानुपलभ्य वसोत्तमः पूजयामास धर्मज्ञो देशकालविभागवित्। कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदिस्थं पूजयामास माययोपात्तविग्रहम्। पाण्डुपुत्रानुपासीनान् प्रश्रयप्रेमसङ्गतान् अभ्याचष्टानुरागाश्रीरन्धीभूतेन चक्षुषा। अहो कष्टमहोन्याय्यं यद्यूयं धर्मनन्दनाः जीवितुं नार्हथ क्लिष्टं विप्रधर्माच्युताश्रयाः। संस्थितेति रथे पाण्डौ पृथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः। सर्वं कालकृतं मन्ये भवतां च यदप्रियं सपालो यद्वशे लोको वायोरिव घनावलिः। यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णोऽस्त्रीगाण्डिवञ्चापं सुहृत्कृष्णस्ततो विपद्। अह्यस्य कर्हिचिद्राजन् पुमान् वेदविधित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि हि। तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानुविहितो नाथ नाथ पाहि प्रजाः प्रभो। एष वै भगवान् साक्षादाद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति वृष्णिषु। अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षाद्भगवान् कपिलो नृप। यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोः सचिवं दूतं सौहृदादथ सारथिम्। सर्वात्मनः समदृशो ह्यद्वजस्यानहङ्कृतेः तत्कृतं मतिवैषम्यं निरवद्यस्य न क्वचित्। तथाप्येकान्तभक्तेषु पश्य भूपानुकम्पितम् यन्मे सोंस्त्यजतः साक्षात् कृष्णो दर्शनमागतः। भक्त्यावेश्य मनो यस्मिन् वाचायन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः। स देवदेवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहम्। प्रसन्नः सारुणलोचनोल्लसन्मुखाम्बुजोध्यानपथश्चतुर्भुजः। सूत उवाच। युधिष्ठिरस्तदाकर्ण्यशयानं शरपञ्जरे अपृच्छद्विविधान् धर्मान् ऋषीणां चानुशृण्वताम्। पुरुषस्वभावविहितान् यथावर्णं यथाश्रमं वैराग्यरागोपाधिभ्यामाम्नातोभयलक्षणान्। दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः। धर्मार्थकाममोक्षांश्च सहोपायान्यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववित्। धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः। यो योगिनश्छन्दमृत्योर्वाञ्छितस्तूत्तरायणः। तदोपसंहृत्य गिरः सहस्रणैर्विमुक्तसङ्गं मन आदिपूरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते मीलितदृग्व्यधारयत्। विशुद्धया धारणया हताशुभस्तदीक्षजैवाशुगतायुधौ यथः निवृत्तसर्वेन्द्रियवृत्तिविभ्रमस्तुष्टावजन्यं विसृजन् जनार्दनम्। श्रीभीष्म उवाच। इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद्विहर्तुं प्रकृतिमुपेजुषि यद्भवप्रवाहः। त्रिभुवनगमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखे रतिरस्तु मे न वद्या। युधितुरगरजो विधूम्रविश्वक्कचलुलितश्रमवार्यलङ्कृतास्ये मम निशितशरैर्विभिद्यमानत्वचि विलसत्कवचेस्तु कृष्ण आत्मा। सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथन्निवेश्य स्थितवति परसैनिकायुरक्ष्णा हृतवति पार्थसखे रतिर्ममास्तु। व्यवहितपृतनामुखं निरीक्ष्य स्वजनवधाद्विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यश्चरणरतिः परमस्य तस्य मेस्तु। स्वनिगममपहाय मत्प्रतिज्ञामृतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाच्चलद्गुर्हरिरिव हन्तुमिभं गतोत्तरीयः। शितविशिखहतो विशीर्णदंशः क्षतजपरिप्लुत आततायिनो मे प्रसभमभिससारमद्वधार्थं स भवतु मे भगवान् गतिर्मुकुन्दः। विजयरथकुटुम्ब आत्ततोत्रे धृतहयरश्मिनि तच्छ्रिये क्षणीये भगवति रतिरस्तु मे मुमूर्षोर्यमिह निरीक्ष्य हतागताः सरूपम्। ललितगतिविलासवल्गुहासप्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुकृतवत्यउन्मदान्धाः प्रकृतिमगन् किल यस्य गोपबध्वः। मुनिगणनृपवर्यसङ्कुलेऽन्तः सदसि युधिष्ठिरराजसूययेषाम् अर्हणमुपवेदयीक्षणीयो मम नृषिगोचर एष आविरात्मा। तमिममहमजं शरीरभाजां हृदि हृदि धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोहः। सूत उवाच। कृष्ण एवं भगवति मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तश्वास उपारमत्। सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीवदिनात्यये। तत्र दुन्दुभयो नेतुर्देवमानववादिताः शशंसुः साधवो राज्ञां खात्पेतुः पुष्पवृष्टयः। तस्य निर्हरणादीनि सम्परे तस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत्। तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदया स्वाश्रमान् प्रयजुः पुनः। ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीम्। पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।